स्वच्छ भारत अभियानम्। भारतभूमिः अस्माकं जन्मभूमिरस्ति। जन्मभूमिः जननीव देव अस्मान् पालयति, पोषयति, संरक्षति च। अस्याः अनेन जलेन फलादीनां रसैः च अस्माकं परिपालनं भवति। अस्याम् उत्पन्नेन तुलेन निर्मितैः वस्त्रैः अस्माकं शरीराणि सुरक्षितानि भवन्ति। अस्याः एव धरातले अस्याः मृत्तिकया गृहाणि निर्माय वयं ससुखं सुरक्षिताः च वसामः। इयं जन्मभूमिः मातुः अपि अधिकम् उपकरोति। अतः इयम् अस्माभिः पूजनीया, वन्दनीया, सम्माननीया, रक्षणीया चास्ति। स्वमातृभूमिरक्षायै, उन्नतै स्वच्छतायै च अस्माभिः सर्वैः पुरुषार्थः करणीयः। भारतदेशः आधुनिकः देशः इति आविश्वं चर्चा अस्ति। देशः अयं चन्द्रयानं निर्माय चन्द्रारोहणं कृतवान्। किन्तु दुःखस्य विषयोऽयं यत् अद्यापि अस्य देशस्य नागरिकाः अनावृत्ते स्थले शौचं कुर्वन्ति। जनाः यत्र कुत्रापि अवकरं क्षिपन्ति, ते यत्र कुत्रापि निष्ठीवन्ति। अनेन अनेकाः समस्याः जायन्ते। तद्यथा बालकानाम् अकालमृत्युः, संक्रामकः रोगाणां विस्तारः च। एतादृशीनां समस्यानां निवारणाय स्वच्छ भारत अभियानस्य परिकल्पना समद्भुता। स्वच्छ भारत अभियानम् इति नाम महाअभियानं भारतस्य प्रधानमन्त्रिणा नरेन्द्र मोदी महाभागेन उद्घोषितम्। 2014 वर्षस्य अक्टोबर् मासस्य 2 दिनाङ्के नवदेहली महानगरस्थे राजघाटे प्रधानमन्त्री नरेन्द्र मोदी सर्वान् भारतवासिनः निवेदयत्, सर्वे स्वच्छ भारत अभियाने योगदानं यच्छन्तु इति। तस्मिन् दिने प्रधानमन्त्री स्वयं स्वहस्ते मार्जनीं धृत्वा नवदेहली महानगरस्थे मन्दिरमार्गे स्वच्छताकार्यं प्रारब्ध। अक्टोबर् मासस्य 2 दिनाङ्के भारतस्य पूर्वप्रधानमन्त्रिणः लाल् बहादुर् शास्त्री महोदयस्य, राष्ट्रपितुः महात्मनः गान्धिनः च जन्मदिवसत्वेन आरब्धम् इदम् अभियानम्। स्वच्छता अभियानस्य प्रमुखानि 3 अङ्गानि सन्ति। नगरक्षेत्रेषु स्वच्छ भारत अभियानम्, ग्रामक्षेत्रेषु स्वच्छ भारत अभियानम्, विद्यालयेषु स्वच्छ भारत अभियानम् च। एषु सर्वाधिकमहत्त्वपूर्णं वर्तते विद्यालयेषु स्वच्छ भारत अभियानम्। यतः समाजस्य भविष्याः बालकाः एव भवन्ति। अतः अस्मिन् अभियाने स्वच्छ भविष्यस्य निर्माणार्थम् अपि प्रयासाः भविष्यन्ति। एषु एते प्रमुखाः सन्ति। विद्यालयेषु वातावरणस्य, जलस्य च स्वच्छता, स्वास्थ्यरक्षा च। पाठ्यक्रमेषु स्वच्छ विद्यालयस्य अभ्यासः। मार्गेषु, यात्रायां, वाहनेषु वा स्वच्छतायाः योगपद्धतीनां व्यवहारः। किञ्चिदपि खादनात् पूर्वं सामूहिक हस्तप्रक्षालनस्य व्यवस्था। बालकानां, बालिकानां च कृते भिन्न शौचालयस्य सुविधा। स्वच्छ भारत अभियानस्य साफल्यहेतोः विद्यालयेषु कक्षायाः समये विद्यार्थिभिः सह वातावरणस्य स्वच्छतायाः, निजस्वच्छतायाः च विषये चर्चा भवेत्। प्लास्टिक् स्यूतानां प्रयोगे प्रतिबन्धः भवेत्। विद्यालयेषु स्थापिताः मूर्तयः प्रतिदिनं सम्मार्जनीयाः। शौचालयस्य, पेयजलस्य च स्थानानि प्रतिदिनं स्वच्छानि करणीयानि। कोऽपि प्रयासः किमपि कार्यं वा असम्भवं न भवति। अतः यदि वयं सर्वे मिलित्वा स्वदेशस्य स्वच्छता अभियाने स्वं अमूल्यं सार्थकं च योगदानं कुर्याम, तर्हि नास्ति तत् दिनं दूरं यदा वयं स्वदेशस्य स्वच्छता विषये पूर्णतया सफला भविष्यामः।